संस्कृतं संस्कृतिश्चैव श्रेयसे समुपास्यताम्। लोकस्य हितकाम्याय भारतं पुनरुज्ज्वलम्। श्रेयः समुद्दिश्य संस्कृतं संस्कृतिं च समाराधयन्तः समीक्षकाः सुधीगणाः स्वागतपुरस्सरं स्वीकुर्वन्तु मदीयां नमनाञ्जलिम्। अहमस्मि लता वसिष्ठः। लोकस्य हितकामनायै भारतं वर्धमानाः अयि समुद्यताः संस्कृतप्रियाः सुहृज्जनाः वार्तावल्याः पुनरपि नवे अंके भवतां समेषामपि स्वागतं कुर्वन् अहमस्मि अत्र उपस्थितः गवीश द्विवेदी। गवीश, वार्तावली दर्शकेभ्यः प्रस्तोतुं किमस्ति अद्य नवीनम् इति सर्वादौ एतदेव स्मारयामः। सम्यक्। दर्शकाः पञ्चप्रभागैः संवलितायां वार्तावल्यां विदेशभूमौ जायमानं भारतीय ज्ञान प्रचार प्रसारणमस्ति अद्यतने कार्यक्रमे अस्माकं कथञ्चित् नूतनप्रयासः। समुचितं। क्रमेण सर्वमपि एतत् प्रसारयितुं स्थिताः सज्जिताः वयं सर्वादौ साम्प्रतम् अमूल्यवचनैः सज्जितं सुभाषितं प्रकाशयामः। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत क्षुरस्य धारा निशिता दुरत्यया दुर्गम पथस्तत्कवयो वदन्ति। उठो, जागो और अपने लक्ष्य को प्राप्त करो। आपके रास्ते कठिन हैं, वे अत्यंत दुर्गम भी हो सकते हैं, लेकिन विद्वानों का कहना है कि कठिन मार्गों पर चलकर ही सफलता प्राप्त होती है। Arise, awake, and strive to attain your goal. The path may be difficult and extremely challenging, but scholars affirm that true success is achieved only by walking such arduous paths. भारतीयं शास्त्राधृतं समाचारं समाश्रित्य समाजं समुन्नतं कुर्वन्तः जनाः श्रमशील साधकत्वेन स्वीक्रियन्ते। दर्शकाः, उद्यमशीलता प्रमाणभूतः हि अस्ति वार्तावल्याः अग्रिमः प्रवाहि वार्ता प्रभागः एषः। प्रधानमंत्री नरेंद्र मोदी पूर्वोत्तर दिग्वर्ती भारतस्य विकासं सुनिश्चेतुं सर्वथा सन्नद्धः। असम राज्ये 5,000 कोटि रूप्यकेभ्यः अपि अधिकमूल्ययुतानां विकासपरियोजनानाम् उद्घाटनं शिलान्यासादिकं च विहितवान् असौ। प्रधानमंत्री नरेंद्र मोदी सेवातीर्थ भवन परिसरस्य नाम्नः अनावरणं विहितवान्। सेवातीर्थे प्रधानमंत्री कार्यालयः, राष्ट्रिय सुरक्षा परिषदः, सचिवालयः, मंत्रिमंडल सचिवालयः च सन्ति, ये पूर्वं भिन्न भिन्न स्थानेषु स्थिताः आसन्। नूतन व्यवस्थायाः कारणात् सम्बद्धानि प्रशासनपराणि कार्याणि आधुनिकस्य, कुशलस्य, नागरिक केन्द्रितस्य च तन्त्रस्य अन्तर्गतं सञ्चालितं स्यात्। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या विज्ञान भवने आयोजिते शक्ति संभृताय भारताय कर्मयोगः इत्यभियाने प्रतिभागं विहितवती। तत्र तया उक्तं यत् सा वर्षेभ्यः संस्थायाः अनुशासनं, कर्मयोगस्य च भावनाम् अवलोकयति, तस्मात् च प्रेरिता अस्ति इति। संसदः द्वयोः सदनयोः ऐषमः अर्थसंकल्पपत्रम् अभिलक्ष्य चर्चात्मकं सत्रं समाप्तिं गतम्। लोकसभायां, राज्यसभायां च एतद् आधृत्य चर्चासत्रं यथानयनम् अनुष्ठितं जातम्। शासनाधिरूढेन पक्षेण अर्थसंकल्पपत्रम् एतद् ऐतिहासिकं प्रतिपादितम्। नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र आयोजिते द्विदिनात्मिके भारत बोधन AI कॉन्क्लेव इत्याख्ये विशिष्टे सम्मेलने केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः कृत्रिम बुद्धिमत्तायाः महत्त्वं विशदितवान्, अथ च एतस्याः विकासः समावेशी भवेत् इत्यपि निरूपितवान्। बांग्लादेशगत संसदीय निर्वाचने बांग्लादेश नेशनल पार्टी किंवा BNP इत्येतत् दलं सम्यक् प्रदर्शनं विधाय बहुमतावाप्तिं विहितवत्। बांग्लादेश नेशनल पार्टी इत्येतस्य दलस्य तारिक रहमान इत्यसौ भावि प्रधानमन्त्रित्वेन सम्भाव्यमाना अस्ति। दूरदर्शनस्य लोकप्रिय पूर्वसमाचार प्रवाचिका सरला माहेश्वरी निधनम् उपगता। दूरदर्शने सौम्य गरिमयमय विश्वसनीयरीत्या समाचार प्रवाचन परायाः सरला माहेश्वरी इत्येतस्याः स्वरः किं वा समग्र प्रस्तुतिः दर्शकवृन्दं विशेषतः आकर्षति स्म। अग्रिमे प्रभागे अर्थात् वृत्त प्रस्तुतिक्रमे अद्य विशेषतः ईरान देशे संस्कृतस्य प्रसारम् अभिलक्ष्य साम्प्रतं प्रस्तूयते आकर्षकं वृत्तम् एतत्।
निखिले अपि विश्वे यथाशक्ति संस्कृतकार्यमस्ति प्रवर्तमानम्। संस्कृताचार्याः भाषाप्रेमिणः च सहस्रशः कार्यकर्तारः विभिन्नप्रकल्पैः संस्कृताध्यापने प्रचारे च देशविदेशेषु सततं कार्यलग्नाः दृश्यन्ते। विभिन्नेषु देशेषु भारतप्रशासनम् अपि एतादृशेषु भाषासंवर्धनप्रकल्पेषु प्रत्यक्षतया परोक्षतया वा सहयोगी भवति। पश्चिमैशिया क्षेत्रगतः प्रसिद्धदेशः अस्ति ईरान् इत्याख्यः। संस्कृतज्ञाः एतं हि आर्याणां देशत्वेन प्रतिपादयन्ति, यस्य इतिहासः वैदिकसभ्यतातः एव समारभते। भारतेरान् देशयोः सभ्यतादिसाम्यं विद्वांसः यथावसरं प्रतिपादयन्ति एव, परं कतिपयेभ्यः मासेभ्यः सांस्कृतिकावबोधार्थं संस्कृतकक्ष्याः ईरान् देशे प्रवर्तन्ते इति तु विशेषः। ईरान् देशस्य राजधान्यां तेहरान् इत्यत्र स्थितेन भारतीय सांस्कृतिक संबंध परिषदः स्वामी विवेकानंद सांस्कृतिक केंद्रेण इमाः कक्षाः आयोज्यन्ते। वस्तुतः संस्कृत पारसीक भाषयोः गाढ संबंधः संस्कृताध्ययनार्थम् ईरान् वास्तव्यान् प्रेरयति इति आचार्याणाम् अभिप्रायः। संस्कृतं पारसीकं च वाग्देव्या नयनद्वयं धन्योऽहमुभयेनापि सानुकम्पं कटाक्षितः। संस्कृताध्ययनस्य वस्तुतः ईरान् देशे अनेकानि कारणानि सन्ति। केचन तत्र योगविषयं पठितुम् इच्छन्ति, केचिच्च आयुर्वेदं, केचन केवलं भारतीयप्रीतिकारणेन संस्कृताभ्यासं तत्र कुर्वन्ति। स्वामी विवेकानंद सांस्कृतिक केंद्रे प्रवर्तमानासु कक्ष्यासु शताधिकाः शिक्षार्थिनः एतस्य अवसरस्य लाभं स्वीकुर्वन्ति। तत्र संस्कृतकक्ष्याः प्रत्यक्षतया अध्यन्तर्जालमाध्यमेन च भवन्ति। यत्र स्वामी विवेकानंद सांस्कृतिक केंद्रस्य निदेशकः प्रोफेसर बलराम शुक्लः अथ तस्य सहयोगिनौ डॉक्टर चंद्रगुप्त मोहित कुमार मिश्रौ यथा समयं यथा यथं च संस्कृतं सपारसीकं पाठयन्ति। सम्बद्धाः परीक्षाः अपि तत्र प्रतिसप्ताहम् आयोज्यन्ते। एतासु कक्ष्यासु संस्कृतसम्भाषणं, तौलनिकं भाषाविज्ञानं च पाठ्यते। पारसीकभाषायां विश्लेषणमपि सर्वसुलभतायै तत्रैव भवति। एतासु कक्ष्यासु ईरान् देशस्य विभिन्नभागेभ्यः शिक्षार्थिनः भाषाभ्यासं कुर्वन्ति। विशेषरूपेण श्रीमद्भगवद्गीतायाः अध्ययनमपि अत्र कार्यते। केचन तथाभूताः शिक्षार्थिनः अपि तत्र सन्ति, ये सप्रवाहं संस्कृतं भाषन्ते। निश्चयेन संस्कृतज्ञानेन लाभान्विताः अध्ययनशीलाः एते ईरान् देशीयाः सनातनज्ञानावगमनेन सह स्वीयं वास्तविकम् इतिहासम् अभिज्ञातुं समर्थाः भवन्ति। संस्कृताध्यापनरूपा वाग्देव्याः एषा सेवा अनारतम् अधिविश्वं प्रवर्तेत। भारतं च स्वज्ञानपरम्परा प्रकाशेन निखिलमपि जगत् प्रकाशितं कुर्यात् इति आस्माकीना कामना। गवीषद्विवेदि विहितं वार्तावलिवृत्तं डीडी न्यूज़। तो मोहब्बत भी महंगी है और तुमने रंजिश खरीद ली। ये कहानी सिर्फ प्यार की नहीं, ये जुनून और चॉइसेस की कहानी है। और हर चॉइस का असर होता है आपकी जिंदगी पर, आपके अपनों पर। इसलिए जब बात हो सेहत की और फिटनेस की, नोवा घी बनाता है रिश्तों को स्ट्रॉन्ग और आपको रखता है हेल्दी एंड फिट। नोवा घी, स्वस्थ भारत का सपना। सुबह की शुरुआत सेहत के साथ। जो खाए गुनगुनाए। देखिए ओ रोमियो इन थिएटर्स नियर यू। आशिकों की कॉलोनी में घर ले लिया इश्क का। MDH की देगी मिर्च, देगी मिर्च का तड़का, अंग अंग फड़का। MDH की देगी मिर्च। मैसेज मैसेज मैसेज। डियर इन्वेस्टर, एक एक्सपर्ट स्टॉक टिप खास आपके लिए। ये ऐप डाउनलोड करो और पैसे डबल करो। एक्सपर्ट जी, बदमाश का बाप हूँ मैं। ऐप डाउनलोड करने से पहले मैं आपका पूरा रिपोर्ट कार्ड निकालूंगा। मैं मूर्ख नहीं हूँ। डिस्टेंस
यूपीआई कहता है अगर कोई ऐसी सलाह दे तो पहले एडवाइजर की पूरी जांच कर ले और कहे मैं मूर्ख नहीं। जाइए आप भी किसी का टेस्ट लीजिए। जब घर का कमाने वाला चला जाता है तो वक्त के साथ शायद उसके जाने का दुख कम हो जाए, लेकिन एक मिडिल क्लास फैमिली फाइनेंशियली टूट जाती है। फैमिली के लिए अपना फर्ज निभाओ। पॉलिसी बाजार पर 2 करोड़ का टर्म लाइफ इंश्योरेंस सिर्फ 700 रुपए महीने से शुरू। माननीय प्रधानमंत्री जी के नेतृत्व में आज एमएसएमई सेक्टर को मिल रहा है टेक्निकल अपग्रेडेशन के लिए वित्तीय सहायता का रास्ता। एमएसएमई के उद्यम से ही आत्मनिर्भर भारत अभियान को सिद्धि मिलेगी। नेशनल SC/ST हब की स्कीम स्पेशल क्रेडिट लिंक्ड कैपिटल सब्सिडी स्कीम के तहत SC/ST वर्ग के सूक्ष्म और लघु उद्यमियों को प्लांट, मशीनरी या इक्विपमेंट्स की खरीद के लिए लिए गए लोन पर 25% या 25 लाख रुपए तक की सब्सिडी का प्रावधान है। आज कितने ही मौजूदा और उभरते SC/ST वर्ग के उद्यमी इन कई सब स्कीम से लाभान्वित हो रहे हैं। आप भी इस योजना का लाभ उठाइए। अधिक जानकारी के लिए www.scshub.in पर जाएं। LIC युवा प्रोफेशनल्स के लिए लाए हैं नव जीवन श्री। करें नियमित प्रीमियम का भुगतान, जीवन बीमा का आनंद लें। प्राप्त करें प्रीमियम के प्रतिशत पर गारंटीकृत एडिशंस। अपने वित्तीय लक्ष्यों के अनुरूप मैच्योरिटी पर गारंटीकृत धनराशि पाएं। मौजूदा पॉलिसी धारकों के लिए आकर्षक अतिरिक्त लाभ आज ही खरीदें। गोल्डी छोले मसाले जहाँ जाए रिश्ते बनाए। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी जो रखे मसालों को हर समय फ्रेश। ईरान देशे आचर्यमाणाः संस्कृतज्ञानप्रसारपरकाः क्रियाकलापाः संस्कृतमानसानां विदुषां सविशेषप्रयासपुरस्सरम् एव साक्षात् स्वरूपं प्राप्यमाणाः सन्ति। अद्यतने कार्यक्रमे विशेष संवादाय अस्माभिः सह अतिथित्वेन उपस्थितः अस्ति प्रोफेसर बलराम शुक्लः। नमः सर्वेभ्यः दर्शकेभ्यः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः विद्वान् यः संस्कृतपारसीकभाषयोः एव विशेषज्ञत्वं भजते। अथ दिल्ली विश्वविद्यालयस्य संस्कृतविभागे आचार्यपदमपि असौ अलङ्करोति। सहैव ईरान देशे भारतीय सांस्कृतिक संबंध परिषदः तत्र नेतृत्वं नाम निदेशकपदे तत्र भूत्वा नाम इदानीं सर्वं तत्र निभालयन् अस्ति। असौ महोदयः अस्ति प्रोफेसर बलराम शुक्लवर्यः। महोदय स्वागतं, नमस्कारः। धन्यवादाः, नमस्कारः भवद्भ्यः सर्वेभ्यो विदर्शकेभ्यः। महोदय, सर्वादौ अहं ज्ञातुकामः यत् भारतीय सांस्कृतिक संबंध परिषदः उद्दिश्य जातं यत्किमपि अस्ति तत्सर्वं नाम तत्र निदेशकपदे नाम भूत्वा भवान् कथम् इव सर्वं प्रपूरयन् अस्ति? सांस्कृतिकपरिषदः मुख्यमुद्देश्यमस्ति विदेशेषु भारतीयसंस्कृतेः सम्यक् प्रदर्शनं। भारतस्य यत् सांस्कृतिकवैशिष्ट्यं वर्तते तत् विदेशेषु तत्र ये भारतमित्राणि सन्ति, भारते स्निह्यन्ति, तेषां यापि रुचिः वर्तते तेषां रुचीनां संवर्धनं, तस्य पोषणम् इत्यादिकं। तत्र ईरानदेशस्य यत् वर्तते स्थानीयं वैशिष्ट्यम् अथवा स्थानीया सीमा, तदधिकृत्य यदपि अस्माभिः कर्तुं शक्यते तत्सर्वं क्रियते। विशिष्य योगकक्षाः, हिन्दीकक्षाः, भारतीयपाकशिक्षणं, विविधदृश्यश्रव्यकार्यक्रमाः। सद्यः एव अस्माभिः संस्कृतकक्षाः अपि आरब्धाः। तथा च सा संस्कृतकक्षा तथा रुचिमादधाति तत्र यत् एवं प्रतीयते यत् सर्वमपि पूर्वं यत् अस्माभिः कृतं तत् संस्कृतभाषायाः कक्षाणां कृते भूमिका भूतमेव आसीत्। एवम्, अस्तु। तर्हि नाम तत्र ये पठन्ति ते संस्कृते अपि अनुरक्ताः? नूनं संस्कृते अनुरक्ताः वर्तन्ते। तेषां कारणानि बहूनि विद्यन्ते संस्कृतं प्रति प्रेम्णः। यतः ईरानीयजनाः स्वजातीयवैशिष्ट्यं प्रति अत्यन्तं रुचिमन्तः सन्ति। ते जानन्ति यत् ते आर्यजातीयः सन्ति, तेषां मूलभाषा संस्कृतसम्बद्धा अथवा संस्कृतमेव आसीत् इति तेषां मनसि बद्धमूला धारणा वर्तते। योगस्य कृते
स्वकीय इतिहासस्य कृते स्वकीयभाषाणां कृते भारतं प्रति प्रेम्णः कृते ते संस्कृतं पठितुम् इच्छन्ति। अथ च हिंदी इत्यादि सर्वासामपि कक्षाणाम् अतिरिच्य संस्कृतकक्षा अस्माकं राजते तत्र। वस्तुतः संस्कृतभाषातः पारसीकभाषायां बहूनि अनुवादकार्याणि जातानि। तथापि आक्षेपः भवति यत् वस्तुतः संस्कृतज्ञाः ये भवन्ति ते नाम अन्याः भाषाः न जानन्ति अथवा भवादृशाः जनाः न सन्ति तथा ये संस्कृतमपि जानन्ति, संस्कृतधुरन्धराः सन्तः अन्यां भाषामपि तथा नाम तथैव समानरीत्या नाम जानन्ति तथा। तर्हि तस्मिन्नपि काले यदा नाम तत्र परिचर्चा भवति तदानीं झटिति नामानि भारतीयाः एते विद्वांसः ये पारसीकभाषायाम् ग्रन्थानाम् अनुवादं विहितवन्तः तथा न प्रायशः श्रूयते। नाम तथा प्रसिद्धिः नास्ति, यदि अस्ति अपि तर्हि नामानि तथा न श्रूयन्ते। तर्हि एवं विधानि नामानि कथञ्चित् भवान् पुरस्कर्तुम् अर्हति? भूतकाले इदानीमपि साम्प्रतिके प्राक्तने अपि पूर्वमपि केचन विद्वांसः एवम् आसन् यैः, परन्तु तथा यथा पारसीकभाषातः संस्कृते संस्कृतभाषायाः पारसीके अनुवादाः सञ्जाताः न तथा संस्कृतभाषायां। तत्र कारणानि बहूनि विद्यन्ते। एकः महेश ठक्कुरः आसीत् मिथिलायाः, सः अक्बरस्य काले एव अक्बर नाम ग्रन्थस्य सर्वदेशवृत्तान्तसङ्ग्रह नाम्ना अनुवादः तेन कृतः। केचन आसन्, अधुनापि काले केचन सन्ति ये एवं कार्यं कुर्वन्ति, परन्तु प्रायः बहूनि कारणानि विद्यन्ते यैः कारणैः एतत् न भवति, उभयभाषावित्वं न भवति। तर्हि एवंविधाः ग्रन्थाः ये सन्ति तान् आधृत्य अपि नाम वस्तुतः शोधादिकर्म तथा सत्यं स्यात्, नूनम् एतत् कार्यम् अत्यन्तं महत्त्वाधायि, विशिष्य राष्ट्रद्वयस्य संस्कृतिद्वयस्य या सजातीया संस्कृतिः वर्तते। यदा भवन्तः ईरान् देशस्य पारसीकभाषा संवलितां संस्कृतिं पठति जानाति तदा आत्मसमर्धनं भवति, भवान् आत्मसमृद्धिर्भवति, भवान् ज्ञातुमर्हति यत् अस्माकं व्याप्तिः कुत्र कुत्र वर्तते। संस्कृतस्य बहवः आयामाः सन्ति, एषोऽपि महान् आयामः वर्तते कश्चन। एकं वातायनम् उद्घाटितं भवति एतेषां ग्रन्थानाम् अध्ययनेन, भाषादृशा भाषाशास्त्रदृशा अध्ययनेन। अत्र ईरान् देशे अपि अल्पीयांशः एव सन्ति केचन ये संस्कृतमपि जानन्ति, यद्यपि ते ज्ञातुमिच्छन्ति, तेषां प्रीतिः महती वर्तते। अतः अस्मादेव कारणात् अस्माकं या सद्यस्का कक्षा प्रक्रान्ता अस्ति, सा कक्षा अत्यन्तं जनान् आकर्षति। छात्राः वर्तन्ते, प्रत्येकमायुवर्गीयाः छात्राः वर्तन्ते, प्रत्येकस्मात् क्षेत्रात् जनाः आगताः सन्ति। अथ च अस्माभिः या सा कक्षा पाठ्यते तस्यां कक्षायां तुलनात्मकं भाषाविज्ञानमपि अस्ति, सम्भाषणमपि वर्तते। यतः अहं चिन्तयामि यत् सम्भाषणादतिरिच्य किञ्चिदन्यद्वस्तु नास्ति संस्कृतगतं भयम् अपसारयितुं। ते छात्राः यदा स्वयं संस्कृतं वक्तुं प्रभवन्ति तदा तेषां महान् आत्मविश्वासः कश्चन उत्पद्यते। तर्हि अस्माकं देशे संस्कृतभारती इत्यादिभिः संस्थाभिः यः आन्दोलनं किञ्चित् यदान्दोलनं कृतमस्ति तस्य लाभः अस्माभिः तत्र गृह्यते। तुलनात्मकं भाषाविज्ञानं भवति एव। अथ च अस्माभिः यथा वयं जलं शब्दस्य प्रयोगं न कुर्मः, आप शब्दस्य प्रयोगं कुर्मः, यतः फारसीके आब अस्ति। पिबामि न कथयामः, आचामति, आशामद्। आप अपः आचामति पारसीके भवति आब आशामद्। तुलनात्मक भाषा विज्ञान दृशा पाठनेन नैकट्यम् इतोपि स्फुटतरं भवति। एवम्। अन्तिमः प्रश्नः मम यत् भवादृशाः उभयभाषावेत्तारः न्यूनाः, तथापि नाम भवता यथा तत्र अध्यापनं विधीयते अतः स्वव्यक्तित्वेन ते नाम प्रेर्यमाणाः सन्ति एव, तर्हि द्वित्राः वा नाम त्रिचतुराः वा तथा विधाः अपि जनाः नूनं भवद्दृष्ट्यां स्युः। सत्यम्, अस्माकं या कक्षा तत्र प्रारब्धा अस्ति
शताधिकं छात्राः तत्र वर्तन्ते, परन्तु तत्र उपविशाः छात्राः तथा सन्ति ये अत्यन्तं निपुणतया संस्कृतं भाषन्ते। तत्र अली कदक्षी नाम कश्चन अस्ति, हस्ती दबिरी अस्ति छात्राणां नाम। अरे एवं पारसिकभाषायां मम मुखे आगच्छति। परन्तु एतत् सर्वः अपि कार्यक्रमः मया एकाकिना न क्रियते, न कर्तुं शक्यते। तत्र निदेशकस्य पदमस्ति, बहूनि कार्यालयीय कार्याणि सन्ति। अत्र अस्माकं मित्रद्वयं वर्तते, डॉक्टर चंद्रगुप्त भारतीयः अस्ति, मोहित मिश्रश्चास्ति। चंद्रगुप्त भारतीयः अत्यन्तं कष्टेन सर्वं सज्जीकृत्य प्रतिसप्ताहं तेषां परीक्षा भवति। छात्राः अपि एवम् अनुभवन्ति यत् एते अध्यापकाः श्रमशीलाः वर्तन्ते, तर्हि तेषां संख्या न्यूना न जायते, छात्रे इतोपि वर्धते श्रमशीलता। तर्हि एतौ द्वौ सुहृदौ अत्यन्तं सम्यक्तया आन्लैन् माध्यमेन साहाय्यम् आचरन्ति। अथ च सर्वमपि सम्यक् भवति। अथ च पश्यामः यत् संस्कृतस्य बीजारोपणं तत्र यदि स्यात् तर्हि अस्माकं कृते। अस्तु, अत्र भवतः सन्देशः कः स्यात्? ये नाम तत्र ईरान् देशे तत्र भवतः साक्षात्काराङ्कनं यदि ते पश्येयुः तर्हि तत्र पारसीकभाषायां भवान् वदन् संस्कृतेन अनूद्य च अत्र सन्देशविशेषम् अत्र भवान् प्रख्यापयितुम् अर्हति। दानिश-आमोज़ान अज़ीज़, शुमाहा मुद्दईयान असलिय ज़बान संस्कृत हस्ती दर ईरान हमेशा मुवफ़्फ़क़ बाशीद। प्रियाणि मित्राणि, भवन्तः अधिकारिणः सन्ति वास्तविकाः संस्कृतभाषायाः ईरान देशे सदैव सफलाः भवन्तु। अनेन दूरदर्शनकार्यक्रमेण भवन्तः संस्कृतम् इतोपि सम्यक् ज्ञातुं शक्नुवन्ति, शिक्षितुं शक्नुवन्ति। अस्तु, संस्कृतपारसीकभाषयोः मध्यगतः यः सम्बन्धः अस्ति सः देशद्वयगतसम्बन्धं वस्तुतः इतोपि दृढं कुर्यात् इति अहं तावत् तत्र इच्छन् अत्र भवन्तं पुनरपि धन्यवादैः वचनैः सभाजयामि। धन्यवादाः यदहम् अत्र आकारितः, विशिष्य भवते अथ च सर्वेभ्योऽपि वार्तावली दर्शकेभ्यः। वर्धतात् संस्कृतं संवर्धतात् सनातनं ज्ञानम्। गवीश गम्भीरचिन्तनक्रमे साम्प्रतं ननुस्मरति सङ्गीतप्रवाहस्य प्रसारः आवश्यकः इति। तावत् रसानुभूतेः अन्तर्गतम् एतस्मिन् प्रभागे प्रस्तूयते सङ्गीतनिर्झरी इत्याख्यः चित्ताकर्षकः प्रभागः। संगच्छध्वम् संवदध्वम् संगो मनांसि जानताम् समानो मन्त्रः समितिः समानी समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम् समानं मनः सह चित्तमेषाम् संगच्छध्वम् संवदध्वम् संवो मनांसि जानताम्। सुन्दर स्वर संगीत समन्वितात् संगीत निर्झरी प्रभागात् परं साम्प्रतं कार्यक्रमस्य अवसानवेला समायाता। दर्शकाः कार्यक्रमेण सममेव संस्कृतस्य प्रचाराय ईरान देशे समाचर्यमाणे प्रयासविषये भवन्तः स्वीयाः प्रतिक्रियाः अवश्यं सम्प्रेषयन्तु इति निवेदनम्। निज प्रतिक्रिया प्रेषणार्थम् अत्र दूरदर्शन पट्टिकायां
अधोलिखितानि संकेतानि समाश्रयन्तु। तावत् संस्कृत वैभव प्रकाशन पुरस्सरं राष्ट्रस्य समुन्नत्यर्थम् आयान्तु सम्मिल्य समनुचरामः एकता मन्त्रं हि एतम्। संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवा भागं यथा पूर्वे संजानाना उपासते। समानीव आकु